हरि ओम श्री गुरुभ्यो नमः। हरि ओम व्यासाया प्रमिते इतिहास रचनोल्लासाय दुर्वादिनाम त्रासाया सकराय सस्तु कृत विश्वासाय दोषद्विषे भासायामुनरम्यतो यसदृशायासाय मासेविने दासाया भयदाय मध्वगुरुहृद्वासाय तुभ्यं नमः। नमश्रोत्र महाशयेभ्यः। अयि मान्याः संस्कृत अभिमानिनः, तत्र भवन्तः महान्तः जानन्त्येव यत् अस्माकं भारतदेशः स्वतन्त्रो भूत्वा पञ्चसप्तति वर्षाणि इदानीं सम्पन्नानि इति। अधुना वयं स्वातन्त्र्य अमृत महोत्सव संभ्रमाचरणे मग्नास्मः। अस्मिन् अवसरे कांचन संस्कृत उपन्यासमालां आयोजयत इति केंद्रीय संस्कृत विश्वविद्यालयः समसूचयत्। तदनुसारेण संस्कृतोत्सव अंगत्वेन च इयं संस्कृत उपन्यासमाला यया उपन्यासमालया संस्कृत विषये संस्कृति विषये च जनानां जागृतिर्भूयात् तादृशीं उपन्यासमाला पूर्णप्रज्ञ संशोधन मन्दिरेण बेंगलुरु नगरस्थेन आयोजितास्ते। अस्यां संस्कृत उपन्यासमालायां अस्माकं संशोधन मन्दिरस्य निदेशकेन डॉक्टर एवी नागसंपिगे महाभागेन आदिष्टोहं संस्कृत साहित्ये सुभाषितानि इति विषयमधिकृत्य यथामति यथाशक्ति किञ्चित् वक्तुं भवतां पुरतः अहम् उपस्थितोऽस्मि। अयि सहृदय महाशयाः, समेषां भवतां एतद् विदितमेव यत् भारतदेशे नैका भाषाः वर्तन्ते इति। भारतदेशस्य एकैकस्मिन् प्रदेशे एकैकत्र एकैका भाषा प्रचलति। कर्णाटकप्रान्ते कन्नडभाषा, आन्ध्रप्रदेशे तेलुगुभाषा, तमिळुनाडुमध्ये तमिळुभाषा, ओरिस्सामध्ये ओरियाभाषा, केरळदेशे मलयाळभाषा, दक्षिणकन्नडप्रान्ते तुळुभाषा, जयपुरप्रदेशे भोजपुरीभाषा, उत्तरभारते हिन्दीभाषा, मणिपुरप्रदेशे मणिपुरीभाषा, पञ्जाबमध्ये पञ्जाबीभाषा, मुस्लिम बाहुल प्रदेशे उर्दू भाषा च प्रचलति। एवं सतीष्वपि नैकासु भाषासु राष्ट्रभाषा भवितुं संस्कृत भाषा एकैव अर्हति, यतो हि तस्यां भाषायां सर्वमस्ति। संस्कृत भाषायां किं नास्ति? कवि कोकिल वाल्मीकि विरचिता रामायण रमणीय कथा इदं प्रथमतया संस्कृत भाषायामेव लब्धास्ति। कुरुक्षेत्र समरांगण गीता विश्ववंदिता भगवद्गीता सापि संस्कृते एव अस्ति। न केवलं भारते, सर्वस्मिन् विश्वे प्रथितं महाभारतं संस्कृत भाषायां लभ्यते। महाभारत विषये उक्तमस्ति, धर्मे चार्थे च कामे च मोक्षे च पुरुषर्षभा, यदि हास्ति तदन्यत्र तन्ने हास्ति कुत्रचित्। चतुर्विध पुरुषार्थ विषये महाभारते यदुक्तं तदेव अन्यत्र उक्तम् अस्ति, अत्र यन्नोक्तं तत् कुत्रापि नोक्तम्। एतादृशं प्रथितं महाभारतमपि संस्कृत भाषायामेव लभ्यते। व्यासमुनि विरचितानि पुराणानि, कालिदास प्रभृतिभिः कविभिः विरचितानि महाकाव्यानि, नाटकानि च संस्कृत भाषायामेव वर्तन्ते। मनु पराशर याज्ञवल्क्य जाबालि प्रभृतिभिः विरचिताः स्मृतिग्रन्थाः संस्कृत भाषायां दृश्यन्ते। ज्योतिषग्रन्थाः, आयुर्वेदग्रन्थाः, शिक्षाग्रन्थाः, व्याकरणग्रन्थाः, दार्शनिकग्रन्थाः, छन्दस्सम्बन्धिग्रन्थाः, निरुक्तग्रन्थाः, कल्पग्रन्थाः संस्कृत भाषायामेव दृश्यन्ते। एवञ्च संस्कृत भाषायां किं नास्ति?
संस्कृत भाषायां सर्वमपि अस्ति। अस्मादेव कारणात् इतर भाषाभ्यः सकाशात् संस्कृत भाषायाः अस्ति वैशिष्ट्यम्। भूषा भूषित योषेव सर्वान् जनान् आकर्षति इयं भाषा। भूषा भूषित योषा काचन वीथ्यां गच्छति चेत् सर्वेषां दृष्टि तत्रैव प्रसरति। एवं सर्वेषां दृष्टिः संस्कृत भाषाया उपरि वर्तते। संस्कृत भाषायां श्रूयमाणायां कस्य मनः प्रफुल्लितं न भवेत्, भवन्तः एव वदत। एतादृशी संस्कृत भाषा कञ्चनं न रञ्जयेत्, सर्वमपि रञ्जयत्येव। अस्यायाः भाषायाः इतरभाषाभ्यः विशिष्टत्वे कारणत्रयमस्ति। एकं कारणम्, इयं भाषा इतरभाषाभ्यः मधुरातिमधुरा। द्वितीयं कारणम्, इयं भाषा इतरभाषाभ्यः मुख्या भाषा। संस्कृतभाषा प्रधानभाषा, संस्कृतभाषायां ज्ञातायां सर्वेऽपि भाषाः सर्वाःपि भाषाः ज्ञातप्रायाः भवन्ति। उपनिषदि ब्रह्मविषये एवं वर्णितमस्ति, लोके तावत् जगति तावत् प्रधानं वस्तु ब्रह्मैव। प्रधाने वस्तूनि प्रधानवस्तूनि ब्रह्मणि ज्ञाते सति अप्रधानम् इदं जगदिदं सर्वं ज्ञातप्रायम्। एवं प्रधानभूषा संस्कृतभाषा ज्ञायते चेत् इतरभाषाः ज्ञातप्रायाः एव भवन्ति। एवञ्च इयं भाषा इतरभाषाभ्यः प्रधानभाषा। अपि च तृतीयं कारणम्, इयं भाषा गीर्वाणभाषा, दैवीभाषा। यस्यां प्रतिदिवसं प्रतिदिनं वयं यान् देवान् पूजयामः ते देवाः अपि स्वदैनन्दिनं व्यवहारम् अस्याम् एव भाषायां कुर्वन्ति। इत्युक्ते अस्य भाषायाः वैशिष्ट्यं किं वक्तव्यम्? सर्वमिदं केनचित् सुभाषितकारेण एवं सङ्गृहीतं, भाषासु मधुरा मुख्या दिव्या गीर्वाणभारति, तस्माच्च काव्यं मधुरं काव्यादपि सुभाषितम्। संस्कृतभाषा तावत् अतीव मधुरा भाषा। कीदृशी मधुरा इत्युक्ते कश्चन कविः कथयति, वाणी पाणितलासक्त वीणारव विडम्बिनी नानाप्रबन्धचतुरा भाति संस्कृतभारती। वाण्याः सरस्वत्याः पाणितले विराजमाना या वीणा वर्तते, वीणातः निस्सरन्ति या मधुरध्वनि वर्तते, आ मधुरध्वनिम् अनुकरोति इयं संस्कृतभाषा। वाणी पाणितलासक्त वीणारव विडम्बिनी इयं संस्कृतभाषा कञ्चनं नरञ्जयति। सर्वासां सकलभाषाणां माता इव सितायां भाषायाम् अस्यां काव्यम् अतीव मधुरम्। काव्यादपि मधुरम् एकमस्ति चेत् तत् सुभाषितम्। न केवलम् एतावत्, सुभाषितस्य माहात्म्यं सुभाषितेष्वेव बहुत्र वर्णितमस्ति। कश्चन सुभाषितकृत् सुभाषितस्य महिमानम् एवं वर्णयति, द्राक्षां लालमुखी जाता शर्करा चाश्वतां गता सुभाषित रसं दृष्ट्वा सुधा भीता दिवं गता। द्राक्षा तावत् अतीव मृद्वी अस्ति, एतत् सर्वं भवन्तः जानन्त्येव। द्राक्षा अतीव मृद्वी किमर्थं जाता इत्युक्ते, सुभाषित माधुर्यं दृष्ट्वा तत्पुरतः मम माधुर्यं जनाः न प्रशंसन्ति इति विचिन्त्य सा म्लानमुखी जाता, अत एव सा मृद्वी अभूत्। अपि च शर्करा च अश्वत्वं गता, नाम अश्ववत् काठिन्यम् अभजत। किमर्थं? सुभाषित माधुर्यस्य अग्रे मम माधुर्यं क्व इति विचिन्त्य काठिन्यं भेजे। सुभाषित रसं दृष्ट्वा अमृतं तावत् भीत अमृतं सुधा, सुभाषित रसं दृष्ट्वा भीता दिवं स्वर्गं गता। अस्मिन् भुवि सर्वे जनाः सुभाषित रस आस्वादनमेव कुर्वन्ति, मां कोऽपि न आस्वादयन्ति, मां कोऽपि न आस्वादयति। सुभाषित रसास्वादनेन कृतकृत्याः जनाः मां नाद्रियन्ते, भूलोके मया कर्तव्यं किमपि नास्ति इति भीता सुधा
स्वर्गं गता। एवं अस्मिन् सुभाषिते सुभाषित रसस्य महत्वं सम्यक् प्रत्यपिपदत् कवि महाशयः। अपि च अन्य श्लोकः वर्तते, सुभाषित श्रवणेन अस्माकं कठिनमपि चित्तं द्रवति। यस्य सुभाषित श्रवणेन चित्तं न द्रवति सः मूर्खः अथवा पशुः। सुभाषितेन गीतेन युवतीनां च लीलया यस्य न द्रवते चित्तं स वै मूर्खोऽथवा पशुः इति कविमहाशयेन वर्णितमस्ति। अपरकविः सुभाषितस्य माहात्म्यम् एवं वर्णयति, संसार विषवृक्षस्य द्वे फले अमृतोपमे सुभाषित रसास्वादः संगति सज्जनैस्सह। मान्याः भवन्तः जानन्त्येव यत् संसारोऽयं विषवृक्षायते इति, संसारोऽयं विषवृक्षतुल्यः इति। संसारे किमपि सुखं नास्ति, अस्ति चेदपि दुःखभूयिष्ठम् अल्पं सुखमेव। संसारसुखं काननचन्द्रिकायते, गहनारण्ये गहनकानने चन्द्रस्य चन्द्रिका भूमौ साकल्येन न प्रसरति। गगनचुम्बि वृक्षाणाम् अवरोधेन तत्र तत्र अल्पमेव दृश्यते चन्द्रप्रकाशः, अन्धकार एव बाहुल्येन बहुत्र दृश्यते। एवं संसारेऽपि दुःखमेव अधिकम्, सुखं तु दुःखभूयिष्ठम् अल्पमेव दृश्यते। अत एव कन्नडभाषायां दासवरेण्यैः श्रीपादराजमहाभागैः उक्तं, काडबेळदिङ्गळो ई संसार कत्तले बेळदिङ्गळो इति। अपि च अत्र कविना संसारस्य विषवृक्षतुल्यत्वं वर्णितं, यतो हि विषवृक्षः तावत् क्षुत्पीडितानां पान्थानां फलादिकं न ददाति। आत सूर्यातपस्तस्थानां पान्थानां स्वच्छायया सुखं न आददाति, प्रत्युत स्वकण्टकैः स्वविषपूरितवातेन च पान्थान् पीडयति, दुःखमेव ददाति। एवं संसारेऽपि दुःखमेव अधिकं सुखम् अल्पं, तस्मात् अस्य संसारस्य विषवृक्षोपमा कविना दत्तास्ति। यद्यपि अयं संसारविषवृक्षः, विषवृक्ष इत्युक्ते तत्र विषफलेनैव भाव्यं, तथापि अस्मिन् विषवृक्षे संसारविषवृक्षस्य अमृतोपमं फलद्वयमस्ति, एकः सुभाषितरसास्वादः, अन्यः द्वितीयः सज्जनसहवासः। विषवृक्षा इत्येपि अस्मिन् संसारे सुभाषितरस आस्वादनेन वयं नितान्तम् आनन्दम् अनुभवामः। एवं विषवृक्षा इत्येपि अस्मिन् संसारे सज्जनसहवासेन अस्माभिः नितान्तम् आनन्दानुभूतिः भवति। एवञ्च संसारविषवृक्षेऽपि अमृतोपमं फलद्वयमस्ति, एकः सुभाषितरसास्वादः, द्वितीयः सज्जनसहवासः। एतत्सुभाषितमेव सुभाषितश्रवणेन अस्माकं समेषां मनः प्रफुल्लितं भवति। सुभाषितमिदं सूक्तिः, सद्वचनं, सदुक्तिः इत्यन्यान्यशब्दैः लोके व्यवक्रियते। काव्येषु, नाटकेषु, रामायण भारत भागवत पुराणादि ग्रन्थेषु नैकानि सुभाषितानि लभ्यन्ते, तेषां साकल्येन परिचयकरणं सीमितसमये न शक्यं, तथापि केषाञ्चन सुभाषितानां लघुपरिचयम् अस्मिन् उपन्यासे कर्तुं यतिषेहम्। एकः प्रथितः श्लोकः वर्तते, विद्यार्थिनः कीदृशाः भवेयुः, विद्यार्थिनां लक्षणं किम् इत्युक्ते, कश्चन कविः कस्मिंश्चित् श्लोके विद्यार्थिनां सर्वाणि लक्षणानि सङ्गृह्य स्वारस्यतया वर्णयति। काकचेष्टा, बकध्यानं, श्वाननिद्रा तथैव च अल्पाहारी, गृहत्यागी, विद्यार्थी पञ्चलक्षणम्। विद्यार्थिना इति ते कथन्ते, ये पञ्चलक्षणवन्तः भवन्ति।
ये पंचलक्षण लक्षिता भवन्ति तेव आदर्श विद्यार्थिनः। तत्र विद्यार्थिनां प्रथम लक्षणं काकचेष्टावत्वं, द्वितीय लक्षणं भगवद्ध्यानवत्वं, तृतीयं लक्षणं श्वाननिद्रावत्वं, एवं चतुर्थं लक्षणं अल्पाहारित्वं, पंचमं लक्षणं गृहत्यागित्वं। एतादृश पंचलक्षण लक्षिताः एव विद्यार्थिनः आदर्श विद्यार्थिनः भवन्ति। प्रथमं तावत् सर्वैः विद्यार्थिभिः काकचेष्टावद्भिभावः, नाम इदान्तन विद्यार्थिनः काकचेष्टावन्तः न भवन्ति, कुचेष्टावन्तः भवन्ति, परन्तु आदर्श विद्यार्थिषु प्रथमं लक्षणं काकचेष्टावत्वं। काकचेष्टावत्वं नाम काकः यत्र कुत्रचित् भूमौ खाद्यं वस्तु दृश्यते चेत् सः काकः एकाकी तं खाद्यपदार्थं न भुङ्क्ति। काकः का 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 इति सर्वान् स्वबन्धून् आहूय तैस्साकं तत् पदार्थं भुङ्क्ति। एवम् आदर्श विद्यार्थिरपि स्वसम्पादिता विद्या विद्यायाः अन्येभ्यः वितरणं कार्यम्। विद्या वितरणं क्रियते चेत् विद्याधनं सम्पूर्णं नष्टं भवति इति न चिन्तनीयम्। व्यये कृते वर्धत एव नित्यं विद्याधनं सर्वधनप्रधानम् इति केनचित् कविना वर्णितमस्ति। विद्याधनम् अन्यान् प्रति शिष्यान् प्रति यावत् प्रयच्छामः तावत् तद्विद्याधनं दिने दिने वर्धते। अतः विद्यार्थिभिस्तावत् स्वसम्पादितविद्यायाः वितरणम् अवश्यं कार्यम्। द्वितीयं लक्षणं बकध्यानवत्वं, जलाशयसमीपे बकपक्षी ध्यानं कुर्वन्निव तिष्ठति। किमर्थं ध्यानं कर्तुं न, ध्यानं कुर्वन्निव तिष्ठति। यदि जलाशये कश्चन मत्स्यः सञ्चरति चेत् झटिति तद्गृहीत्वा भुङ्क्ति। मत्स्यग्रहणे यादृशी एकाग्रता बकपक्षिणः भवति तादृशी एकाग्रता विद्यासम्पादने विद्यार्थिनाम् आवश्यकी। नाम बकपक्षिवत् एकाग्रतावद्भिः विद्यार्थिभिः भाव्यम्। अतः बकध्यानवत्वं द्वितीयलक्षणं विद्यार्थिषु आवश्यकम्। तृतीयलक्षणं श्वाननिद्रा, श्वा नाम शुनकः कुक्कुरः, सः अतीव निद्रां न करोति, अल्पनिद्रामेव करोति। कश्चन चोरः आगच्छति चेत् भौ भौ इति भषित्वा तान् तत्प्रदेशात् निष्कासयति, अल्पनिद्रामेव करोति। तथा विद्यार्थिभिरपि अल्पनिद्रावद्भिः भाव्यम्। दीर्घनिद्रा क्रियते चेत् विद्यार्थिनां विद्याध्ययने आसक्तिः नश्यति। अतः विद्यार्थिभिः लघुनिद्रावद्भिः अल्पनिद्रावद्भिः भाव्यम्। एतद् विद्यार्थिनां तृतीय लक्षणम्। एवम् अल्पाहारित्वं, विद्यार्थिनस्तावत् अल्पाहारिणः भवेयुः। विद्यार्थिभिः बह्वन्नं भुज्यते चेत् अजीर्णं भवति तदन्नं, रोगरुजिनादिकं भवति। यदा रोगरुजिनादिना रुग्णाः ते भवन्ति तदा अध्ययनं कर्तुं न शक्यते, विद्याध्ययनं कर्तुं न शक्यते। विद्याध्ययने रतैः विद्यार्थिभिः आहारः अल्पतया स्वीकार्यः, अल्पाहारे स्वीकृते एव ते नीरोगिणः भवन्ति, विद्याभ्यासे विशेषतः दत्तचित्ताः भवन्ति। एतस्मात् कारणात् तत्र चतुर्थं लक्षणम् अल्पाहारित्वं निविष्टं वर्तते। तत्र आहारः कियत् स्वीकर्तव्यम्? कश्चन आयुर्वेदे उक्तमस्ति, दौभागौ पूरयेदन्मे। अस्माकं शरीर उदरे भागचतुष्टयं वर्तते, तत्र आहारं भागद्वयेन, तत्र भागद्वयम् आहारेण पूरयेत्। एकं भागं जलेन पूरयेत्। वायोसञ्चरणार्थाय भागमेकं विसर्जेत्, वातसञ्चारार्थम् एकं भागं विसर्जेत्। एवम् आयुर्वेदे उक्तमस्ति, परन्तु वयं किं कुर्मः? उदरस्थं भागचतुष्टयमपि आहारपूरणे एव भागचतुष्टयम् उपयुञ्ज्महे। एवं चेत् कथम् आरोग्यादिकं भवेत्? अल्पाहारित्वम् आरोग्यस्य हितभाषी मितभाषी मितभुक् हितभुक् क्षुतभुक्। यथा
क्षुत्पीडा भवति तदैव भोक्तव्यम्। तदपि हितमेव भोक्त उदरस्य यदितं तदेव भोक्तव्यम्। हितभुक् मितभुक् मितम् अल्पमेव भोक्तव्यम्। यः हितभुक् भवति यः मितभुक् भवति यः क्षुतभुक् भवति सः नीरोगी भवति। अस्माभिरपि विशेषतः विद्यार्थिभिः नीरोगिभिः भाव्यम्। नाम अल्पाहार स्वीक्रियते चेत् ते नीरोगिणः भवन्ति, तदा विद्याध्ययने विशेष आसक्तिः तेषां भवति। अतः अल्पाहारित्वं चतुर्थं लक्षणम्। अपि च पञ्चमं लक्षणं गृहत्यागित्वम्। विद्याध्ययने आसक्तिः विद्यार्थिभिः गृहं त्यक्त्वा गुरुकुलं गत्वा गुरुशुश्रूषणादिकं कृत्वा विद्याध्ययनं कर्तव्यम्। यदि गृहे एव विद्यार्थिनः तिष्ठन्ति तर्हि सम्यक् विद्याध्ययनं न भवति। गृहे तावत् गृहे मातापित्रोः विशेषलालनेन विद्यार्थिनः दुरहङ्कारिणः भवन्ति, अध्ययने दत्तचित्ता न भवन्ति। तस्मात् कारणात् विद्याध्ययने रतैः विद्याध्ययन आसक्तिवद्भिः विद्यार्थिभिः गृहं विशेषतः त्याज्यं गृहं त्यक्त्वा गुरुकुलं गत्वा गुरोः सकाशे स्थित्वा गुरुशुश्रूषणादिकं कृत्वा विद्याध्ययनं कर्तव्यम्। एवं कृते एव ते नैजविद्यां सम्पादयितुं प्रभवन्ति। एवञ्च विद्यार्थिना ते भवन्ति ये पञ्चलक्षणलक्षिता भवन्ति। विद्यार्थिनां लक्षणानि यानि वर्तन्ते तानि सर्वाणि लक्षणानि अस्मिन् सुभाषितश्लोके अल्पसुभाषितश्लोके सर्वे विषयाः सङ्गृहिताः सन्ति। संस्कृतसुभाषितानाम् इदं वैशिष्ट्यं यद् वक्तव्यं बहु अस्ति तत्सर्वमपि कस्मिंश्चित् श्लोके एव सङ्गृह्य सुभाषितकाराः दास्यन्ति। एवम् अन्यः एकः सुभाषितः वर्तते, यौवने वार्धके चैव केसरीभात् विशिष्यते। अस्य श्लोकस्य आपाततः प्रतीयमानः अर्थः एव अन्यः, परन्तु नैजार्थः अन्यः वर्तते। आपातः किं प्रतीयते? लोके तावत् केसरीभात् वाङ्गीभात् खाराभात् इत्यादिकं नानाविधं भात् वर्तते, तत्र केसरीभात् विशिष्यते। केसरीभात् अतीवश्रेष्ठं। केसरीभात् इति प्रतिदिनं वयं स्वीकुर्मः, वयं दष्टपुष्टाः दृढाङ्गकायाः भवेव, नीरुजश्च भवामः इति अस्य श्लोकस्य आपातार्थः प्रदीयते। यौवनेऽपि वार्धक्येऽपि केसरीभात् एव सर्वैरपि स्वीकर्तव्यं, तेनैव वयं आरोग्यवन्तः भवेम इति अस्य श्लोकस्य आपातः प्रतीयमानार्थः। परन्तु अस्य श्लोकस्य अयम् अर्थः न, तत्र पदच्छेदः तथा केसरीभात् इति पदच्छेदः न कार्यः, किन्तु यौवने वार्धके चैव केसरी इभात् विशिष्यते। केसरी इत्युक्ते सिंहः, केसराः अस्य सन्ति इति केसरी नाम सिंहः, इभ नाम गजः। यौवने वा भवतु वार्धके वा भवतु केसरी केसरी एव, सिंह सिंह एव। बाल्यावस्थायामपि शैशवावस्थायामपि यौवनावस्थायामपि वार्धक्यावस्थामपि सिंह एव गजोपरि आक्रमणं करोति। परन्तु गजो बाल्येऽपि भवतु यौवनेऽपि भवतु वार्धक्ये भवतु सिंहोपरि आक्रमणं न करोति। सिंहः पराक्रमशाली अतिबलिष्ठः प्राणी, तदपेक्षया गजः तावत् बलिष्ठः प्राणी न। गजः बलिष्ठः परन्तु सिंहोपरि तस्य कोऽपि पराक्रमः नास्ति। सर्वदापि यौवने वार्धके चैव सिंह एव, सिंहशिशुरूपे भवतु सिंह एव आक्रमणं करोति, गजः कदापि सिंहोपरि आक्रमणं न करोति। अतः यौवने वार्धके चैव सिंह सिंह एव, गजः गजः एव इति अस्य श्लोकस्य अर्थः। अपि च संस्कृतसाहित्ये सुभाषितमध्ये एव नैकविधाः कूटश्लोकाः दृश्यन्ते। तत्र कूटश्लोकेषु आपाततः एकः अर्थः प्रदीयते, परन्तु नैजार्थः अन्यः एव भवति। तस्य उदाहरणतया स्थालीकुलाकन्यायेन उदाहरणमेकम् अस्मिन् सन्दर्भे दातुम् अहम् अभिलषामि। एकः श्लोकः वर्तते, प्रातर्द्यूतप्रसङ्गेन मध्याह्ने स्त्रीप्रसङ्गतः रात्रौ चोरप्रसङ्गेन
कालो गच्छति धीमतां। अस्माकं प्राचीनाः कालहरणं टाइम पास कथं कुर्वन्ति स्म, इदानीं समयहरणं कर्तुं नानाविधानि उपकरणानि लभ्यन्ते। केचित् दूरदर्शनं दृष्ट्वा समययापनं कुर्वन्ति, केचित् आकाशवाणीं श्रुत्वा समययापनं कुर्वन्ति, केचित् व्हाट्सएप फेसबुक इत्यादिकं उपयुज्य समयहरणं कुर्वन्ति, केचित् वृत्तपत्रिकां पठित्वा समयहरणं कुर्वन्ति, मासपत्रिकां पठित्वा समयहरणं कुर्वन्ति, षाण्मासिकीं पठित्वा समयहरणं कुर्वन्ति, वार्षिकपत्रिकां पठित्वा समयहरणं कुर्वन्ति। इदानीं काले समयहरणाय नैकमाध्यमानि सन्ति, परन्तु पूर्वस्मिन् काले एतादृशं नासीत् किल, ते समयहरणं कथं कुर्वन्ति स्म। अस्मिन् विषये कश्चन सुभाषितकारः वदति, काव्यशास्त्रविनोदेन कालो गच्छति धीमता। काव्यशास्त्रविनोदेन ते कालसमयं कालयापनं कुर्वन्ति स्म। अस्मिन् श्लोके वदति, अस्मिन् श्लोके कूटश्लोके एवं वर्णितमस्ति, अस्माकं प्राचीनाः कथं समययापनं कुर्वन्ति स्म। प्रातर्दूतप्रसङ्गेन, मध्याह्ने स्त्रीप्रसङ्गतः, रात्रौ चोरप्रसङ्गेन कालो गच्छति धीमता। प्रातर्दूतप्रसङ्गेन, प्रातःकाले दूतक्रीडां क्रीडित्वा प्रातःकालं यापयन्ति स्म, मध्याह्ने स्त्रीविचारं कृत्वा समययापनं कुर्वन्ति स्म, रात्रौ चोरप्रसङ्गेन, चोरस्य प्रसक्तिः कदा भवति, रात्रावेव किल। दिवा चोरा, इदानीं दिवा अपि चोराः आगच्छन्ति, परन्तु पूर्वस्मिन् काले प्रायेण चोराः रात्रावेव आगच्छन्ति, यतोहि तत्र प्रकाशादिकं न भवति, चौर्यकर्मणि प्रशस्तसमयः रात्रिकाले एव, अतः रात्रौ चोरविचारादिकं कृत्वा समययापनं कुर्वन्ति स्म इति आपाततः प्रतीयते, वदन्तु तथा न। अस्माकं प्राचीनाः काव्यशास्त्रविनोदेन कालं यापयन्ति। अस्य श्लोकस्य आपातार्थः एवमस्ति, परन्तु अन्तर्गतार्थः अन्यार्थः। अश्लोकस्य कः अर्थः? एवं तस्य अर्थः करणीयः, प्रातर्दूतप्रसङ्गेन, दूतस्य प्रसङ्गः सन्दर्भः यस्मिन् महाभारतग्रन्थे, तादृशमहाभारतग्रन्थश्रवणेन प्रातःकालं यापयन्ति स्म। प्रातःकाले महाभारत अध्ययनादिकम् अस्माकं प्राचीनाः कुर्वन्ति स्म। मध्याह्ने स्त्रीप्रसङ्गतः, स्त्रियः सीतादेव्याः, जगन्मातुः पुनीतायाः, सीतायाः प्रसङ्गः सन्दर्भः यस्मिन् ग्रन्थे भवति, रामायणग्रन्थे भवति, तादृशरमणीयरामायणग्रन्थश्रवणेन मध्याह्नकालं यापयन्ति स्म। अनेन इदं विदितं भवति, अस्मत्प्राचीनाः ऋताकालहरणं न कुर्वन्ति स्म, मध्याह्नकाले रमणीयरामायणकथां श्रुत्वा वाचयित्वा समययापनं कुर्वन्ति स्म। रात्रौ चोरप्रसङ्गेन, रात्रौ चोरस्य विचारादिकं कृत्वा कालयापनं कुर्वन्ति स्म इति न मन्तव्यं। चोरो नाम श्रीकृष्णः, सः साक्षान्नारायणस्य अवतारः। नारायणो नाम नरो नराणां प्रसिद्धचोरः कथितपृथिव्याम्, अनेकजन्मार्जितपापसञ्चयं हरत्यशेषं स्मृतमात्र एव। नारायणो नाम इति प्रसिद्धः चोरः अस्ति, सः स्मृतमात्र एव, तस्य स्मरणमात्रेण अस्माकं सर्वाणि पापानि सः हन्ति इति नारायणस्य प्रसिद्धिरस्ति। तादृशनारायणस्य अवतारः श्रीकृष्णः, सः सोऽपि कृष्णावतारे चौर्यादिकं कृतवान्, अतः चोरस्य नाम श्रीकृष्णस्य। तस्य सन्दर्भः प्रसङ्गः यस्मिन् ग्रन्थे भवति, भागवतग्रन्थे भवति, तादृशभागवतग्रन्थश्रवणेन रात्रिकालं यापयन्ति स्म। एवं धीमतां कालः प्रातः महाभारतश्रवणेन, मध्याह्ने रामायणश्रवणेन, रात्रौ भागवतश्रवणेन भवति स्म। ऋताहरणं समयहरणम् अस्माकं प्राचीनाः कदापि न कुर्वन्ति स्म इति अस्य श्लोकस्य नैजाशयः। संस्कृतसाहित्ये एतादृशश्लोकाः बहवः भवन्ति, आपाततः एकः अर्थः, परन्तु विचार्यमाणे अन्यः अर्थः तश्लोकात् निस्सरति। उदाहरणमेकम् अन्यं ददामि, समग्रस्य सुन्दरकाण्डस्य सारः एकस्मिन् श्लोके केनचित् कविना स्वारस्येण सङ्गृहीतः। रामायणे तावत् काण्डसप्तकं वर्तते, सप्तकाण्डेषु सुन्दरकाण्डस्य विशिष्टं स्थानम्,
सुंदरे किं न सुंदरम, सुंदरे सुंदरो रामो, सुंदरे सुंदर कपिः, सुंदरे सुंदरी लंका, सुंदरे किं ससुंदरम। सुंदरकांडम सर्वं सुंदरमयम्, अर्थालंकारैः शब्दालंकारैश्च अतीव मनोहरं सुंदरकांडम्। सुंदरकांडस्य समग्रस्य सुंदरकांडस्य संग्रह केन कृत्वा स्वारस्येन एकेन अल्पश्लोकेन संगृहीतोऽस्ति। सः श्लोकः एवमस्ति, चतुर्थजः पञ्चमगः, दृष्ट्वा तु प्रथमात्मजाम्, तृतीयं तत्र निक्षिप्य द्वितीयं हेतरत् पुनः। अस्मिन् श्लोके किम् उच्यते इति आपाततः न ज्ञायते एव। चतुर्थजः, चतुर्थात् जातः कः न ज्ञायते। पञ्चमगः, पञ्चमः पञ्चमे गमनवान्, पञ्चमः कः तत्र गमनवान् कः न ज्ञायते। दृष्ट्वा तु प्रथमात्मजाम्, प्रथमायाः पुत्री, प्रथमायाः पुत्री का न ज्ञायते। तृतीयं तत्र निक्षिप्य, तृतीयं किम्, तत्र इत्यत्र किं ग्राह्यं, तृतीयं नाम किं, किं तत्र निक्षिप्तम् इति न ज्ञायते। द्वितीयं अतरत् पुनः, पुनः द्वितीयम् अतरत् न ज्ञायते। परन्तु अस्य श्लोकस्य स्वारस्यभूतार्थः अयमस्ति, चतुर्थजः नाम पृथिवी जल तेजस्सु वायु आकाश पंचभूतानि, पंचभूतेषु चतुर्थो वायुः। चतुर्थजः नाम वायुजः, वायुपुत्रः हनुमान्। पंचमः, पंचमगः पृथिव्यप् तेजो वायु आकाश, पंचभूतेषु पंचमं आकाशम्। आकाशे गमनवान् सन् वायुपुत्रः हनुमान्, आकाशगामी सन्। दृष्ट्वा तु प्रथमात्मजाम्, प्रथमायाः, प्रथमा का पृथिवी, पृथिव्यायाः आत्मजा पुत्री का सीता। लंकायां विद्यमानां सीतां दृष्ट्वा वायुपुत्रः हनुमान्, आकाशगामी सन्। प्रथमात्मजाम्, प्रथमायाः भूदेव्याः पुत्रीं सीतां दृष्ट्वा तृतीयं तत्र निक्षिप्य, तृतीयं नाम पृथिवी जल तेजः, तेजः अग्नि, अग्निं तत्र लंकायां निक्षिप्य नाम स्वलांगूल अग्निना लंकां भस्मीकृत्य द्वितीयं हतरत् पुनः। द्वितीयं नाम पृथ्वी जलं नाम समुद्रं अतरत् इति सुंदरकांडस्य समग्रस्य सारः अस्मिन् श्लोके कविना संग्रहीतोऽस्ति। एवं संस्कृतसाहित्ये नैकानि सुभाषितानि वर्तन्ते, परन्तु सीमितसमये यावच्छक्यं तावदेव वर्णितं। मम भाषणे यदि दोषा स्युः तर्हि क्षन्तव्योऽयं जनः इति सम्प्रार्थ्य, स्वातन्त्र्योत्सव अङ्गत्वेन, संस्कृतोत्सव अङ्गत्वेन सर्वेषां विदुषां अविदुषां द्विषां समेषां शुभकामनाः।